न भयं क्वचिदाप्नोति न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः बलरूपगुणान्वितः न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगाद् रोगार्तो मुच्यते रोगाद् बद्धो मुच्येत बन्धनात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः मुच्येतापन्न आपदः रोगार्तो मुच्यते रोगाद् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्याशु दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमं पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः नित्यं भक्तिसमन्वितः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगाद् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः